अथ चतुस्सप्ततितमोऽध्यायः। ज्येष्ठानक्षत्रम् तृतीयचरणम्। शिव उवाच। बीजापुर इति ख्याते पुरदेवी मनोहरे वसन्ति बहवो वर्णा यतिनश्च वनिग्जनाः। तन्मध्ये शूद्र एको हि ताम्बूलं च करोति सः। सुरापी च स वै नित्यम् ताम्बूलविक्रयी शिवे। तस्य पुत्रद्वयम् जातम् धनम् च बहु सञ्चितम्। ततस्तु दैवयोगेन महाधनमदेन च ज्येष्ठपुत्रस्य हरणम् कृतम् तेन वरानने। स्वभार्यार्थे तदानीम् तु पत्नी तस्य कृतेन हि पुत्राभ्याम् च भवेद्वैरम् पत्न्या सह विशेषतः। प्रत्यहम् भुज्यते तेन पुत्रपत्नी तथा धमः। एवम् बहुदिने जाते तस्य मृत्युरभूत् शिवे। ततो वै नरके घोरे यमदूतैर्यमाज्ञया निक्षिप्तो वै ततो देवी 6 वर्षसहस्रकम्। कृमिभिर्घोरवक्त्रैश्च भुक्त्वा नरकयातनम् नरकान् निर्गतो देवी श्वानयोनिम् ततो लभेत्। ततो वृषभयोनिम् च मानुषत्वम् ततो गतः। पूर्वजन्मनि भो देवी 10 वर्णान् ददौ बहु। तत्फलेनेह भो देवी धनधान्ययुतस्तदा। पुत्रस्य पत्नीम् भुक्त्वा तु पुत्रस्यैव वधः कृतः। तत्पापफलतो देवी ह्यपुत्रश्च ज्वरी तथा। व्याधिश्च बहुधा तस्य चाङ्गेषु महती व्यथा। तदा चिन्तासमायुक्तौ रात्रौ निद्रा न लब्धवान्। स्ववित्तस्य 3 भागम् प्रगृह्य हरवल्लभे कूपम् च खानयामास तडागम् जीर्णमुद्धरेत्। पौर्णमासी व्रतम् देवी सकलत्रस्तदा करोत्। शिवस्य पूजनम् लक्षम् ब्राह्मणेभ्यश्च कारयेत्। कृष्णाम् च गाम् च वृषभम् ब्राह्मणाय प्रदापयेत्। गायत्री मूलमन्त्रेण तथा लक्षप्रमाणतः जपम् वै कारयामास हवनम् तद्दशांशतः। मार्जनम् तर्पणम् देवी दशांशम् चैव कारयेत्। पुत्रस्य प्रतिमाम् तद्वत् स्वर्णवस्त्रसमन्विताम् फलपञ्चदशस्यैव निमिताम् रत्नभूषिताम् पूजाम् कृत्वा विधानेन ब्राह्मणाय प्रदापयेत्। एवम् कृतेन सन्देहः शीघ्रम् पुत्रमवाप्नुयात्। व्याधिश्च प्रशमम् याति काकवन्ध्या लभेत् सुतम्। मृतवत्सा लभेत् पुत्रम् चिरञ्जीविनमुत्तमम्। इति 4सप्ततितमोऽध्यायः।